पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि
मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवत्तानुसारिणीं तारिणीं दीर्घसंसारो
सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारवीं दीर्घसंसारो सागरस्य कुलोद्भवाम्
ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि मनोवृत्तानुसारिणीं तारणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नीमनोरमां देहि
मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारो
सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोव्यक्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम्
ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दीर्घसंसारो सागरस्य कुलोद्भवाम्।